अथ समस्त पापनाशक विष्णु स्तोत्रम्। पुष्कर उवाच परदार परद्रव्य जीवहिंसादिके यदा प्रवर्तते निर्णाम चित्तं प्रायश्चित्तं स्तुतिस्तदा विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थं अहंकार गतिं हरिं चित्तस्थं ईश व्यक्तं अनन्तं अपराजितं विष्णु मीड्यमशेषेण अनादि निधनं विभुं विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यच्चाहन्कारगो विष्णुर्यद् विष्णुर्मयि संस्थितं करोति कर्म भूतोऽसौ स्थावरस्य चरस्य च तत्पापनाशमायातु तस्मिन्नेव हि चिन्तिते ध्याययो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात् तम् उपेन्द्रमहं विष्णुर्प्राणतार्तिर्हरं हरिं जगत्यस्मिन्निराधारे मज्यमाने तमस्यद् हस्तावलम्बनं विष्णुं प्रणमामि परात्परं सर्वेश्वरस्य विभो परात्मन्ध्योऽखजः ऋषिकेश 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 नमोऽस्तु ते नृसिंहानन्त गोविन्द भूतभावन केशव दुरुक्तं दुष्कृतं ध्यायतं समयाघं नमोऽस्तु ते यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यं महदत् उग्रं तच्छम्यं नय केशव ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्ध्यातः पापं प्रशम्याच्युत यथापराहने सायाहने मध्याहने च तथा निशि कायेन मनसा वाचा कृतं पापमजानता जानता च ऋषिकेश पुण्डरीकाक्ष माधव नामत्रयोच्चारणतः पापं यातु मम क्षयं शरीरं मे ऋषिकेश पुण्डरीकाक्ष माधव पापं प्रशम्याद्य त्वं वाक् कृतं मम माधव यद्भुजन् यत् स्वप्नस्तिष्ठन् गच्छन् जाग्रत् यथा स्थितः कृतवान् पापमद्याहं कायेन मनसा गिरा यत् स्वल्पमपि यत् स्थूलं कुयोनि नरकावहं तद् यातु प्रशमं सर्वं वासुदेवानुकीर्तनात् परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकृतिते विष्णो यत् पापं तत् प्रणश्यतु यत् प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं सूर्यस्तत्पदं विष्णोस्तत्सर्वं समयत्वघं पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि शरीरैर्मानसैर्वाग्जैः कृतैः पापैः प्रमुच्यते सर्वपापग्रहादिभ्यो याति विष्णोः परं पदं तस्मात् पापै कृते जाप्य स्तोत्रं सर्वाघमर्दनं
प्रायश्चित्तम् अघौघानां स्तोत्रं व्रतकृते वरम् प्रायश्चित्तः स्तोत्रजपैर्विरतैर्नाशयति पातकम् ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। पुष्कर उवाच परदार परद्रव्य जीवहिंसादिके यदा प्रवर्तते निर्णाम चित्तं प्रायश्चित्तं स्तुतिस्तदा विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थं अहंकार गतिं हरिं चित्तस्थं ईश व्यक्तम् अनन्तम् अपराजितम् विष्णुमीड्यमशेषेण अनादिनिधनं विभुं विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यच्चाहन्कारगो विष्णुर्यद् विष्णुर्मयि संस्थितं करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च तत्पापनाशमायातु तस्मिन्नेव हि चिन्तिते ध्याययो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात् तम् उपेन्द्रमहं विष्णुर्प्राणतार्तिर्हरं हरिं जगत्यस्मिन्निराधारे मज्यमाने तमस्यद् हस्तावलम्बनं विष्णुं प्रणमामि परात्परम् सर्वेश्वरस्य विभो परात्मन्ध्योऽखजः ऋषिकेश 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 नमोऽस्तु ते नृसिंहानन्त गोविन्द भूतभावन केशव दुरुक्तं दुष्कृतं ध्यायतं समयाघं नमोऽस्तु ते यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यं महदत् उग्रं तच्छम्यं नय केशव ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्ध्यातः पापं प्रशम्याच्युत यथापराहने सायाहने मध्याहने च तथा निशि कायेन मनसा वाचा कृतं पापमजानता जानता च ऋषिकेश पुण्डरीकाक्ष माधव नाम त्रयोच्चारणतः पापं यातु मम क्षयं शरीरं मे ऋषिकेश पुण्डरीकाक्ष माधव पापं प्रशम्याद्य त्वं वाक् कृतं मम माधव यद्भुजन् यत् स्वप्नस्तिष्ठन् गच्छन् जाग्रत् यथा स्थितः कृतवान् पापमद्याहं कायेन मनसा गिरा यत् स्वल्पमपि यत् स्थूलं कुयोनि नरकावहं तद् यातु प्रशमं सर्वं वासुदेवानुकीर्तनात् परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकृतिते विष्णो यत् पापं तत् प्रणश्यतु यत् प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितम् सूर्यस्तत्पदं विष्णोस्तत्सर्वं समयत्वघं पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि शरीरैर्मानसैर्वाग्यैः कृतैः पापैः प्रमुच्यते
सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम्। तस्मात् पापै कृते जाप्य स्तोत्रं सर्वाघमर्दनम्। प्रायश्चित्तम् अघौघानां स्तोत्रं व्रतकृते वरम्। प्रायश्चित्तः स्तोत्रजपैर्विरतैर्नाशयति पातकम्। ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। पुष्कर उवाच परदार परद्रव्य जीवहिंसादिके यदा प्रवर्तते निर्णामचित्तं प्रायश्चित्तं स्तुतिस्तदा। विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थम् अहङ्कारगतिं हरिं। चित्तस्थम् ईश व्यक्तम् अनन्तम् अपराजितम्। विष्णुमीड्यमशेषेण अनादिनिधनं विभुम्। विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत्। यच्चाहङ्कारगो विष्णुर्यद्विष्णुर्मयि संस्थितं। करोति कर्म भूतोऽसौ स्थावरस्य चरस्य च। तत्पापनाशमायातु तस्मिन्नेव हि चिन्तिते। ध्याययो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात्। तम् उपेन्द्रमहं विष्णुर्प्राणतार्तिर्हरं हरिं। जगत्यस्मिन्निराधारे मज्यमाने तमस्य हस्तावलम्बनं विष्णुं प्रणमामि परात्परम्। सर्वेश्वरस्य विभो परात्मन्ध्योऽखजः। ऋषिकेश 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 नमोऽस्तु ते। नृसिंहानन्त गोविन्द भूतभावन केशव। दुरुक्तं दुष्कृतं ध्यायतं समयाघं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना। अकार्यं महदत् उग्रं तत्क्षम्यं नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण। जगन्नाथ जगद्ध्यातः पापं प्रशम्याच्युत। यथापराह्ने सायाह्ने मध्याह्ने च तथा निशि। कायेन मनसा वाचा कृतं पापमजानता। जानता च ऋषिकेश पुण्डरीकाक्ष माधव। नामत्रयोच्चारणतः पापं यातु मम क्षयम्। शरीरं मे ऋषिकेश पुण्डरीकाक्ष माधव। पापं प्रशम्याद्य त्वं वाक् कृतं मम माधव। यद्भुजन् यत् स्वप्नस्तिष्ठन् गच्छन् जाग्रत् यथा स्थितः। कृतवान् पापमद्याहं कायेन मनसा गिरा। यत् स्वल्पमपि यत् स्थूलं कुयोनि नरकावहं। तद् यातु प्रशमं सर्वं वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत्। तस्मिन् प्रकृतिते विष्णो यत् पापं तत् प्रणश्यतु। यत् प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितम्। सूर्यस्तत्पदं विष्णोस्तत्सर्वं समयत्वघम्।
पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि शरीरैर्मानसैर्वाग्यैः कृतैः पापैः प्रमुच्यते सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम् तस्मात् पापैः कृतैः जाप्य स्तोत्रं सर्वाघमर्दनम् प्रायश्चित्तम् अघौघानां स्तोत्रं व्रतकृते वरम् प्रायश्चित्तः स्तोत्रजपैर्विरतैर्नाशयति पातकम् ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। पुष्कर उवाच परदार परद्रव्य जीवहिंसादिके यदा प्रवर्तते निर्णाम चित्तं प्रायश्चित्तं स्तुतिस्तदा विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः नमामि विष्णुं चित्तस्थम् अहङ्कारगतिं हरिं चित्तस्थम् ईश व्यक्तम् अनन्तम् अपराजितम् विष्णुमीड्यमशेषेण अनादिनिधनं विभुं विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यच्चाहङ्कारगो विष्णुर्यद् विष्णुर्मयि संस्थितं करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च तत्पापनाशमायातु तस्मिन्नेव हि चिन्तिते ध्याययो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात् तम् उपेन्द्रमहं विष्णुर्प्राणतार्तिर्हरं हरिं जगत्यस्मिन्निराधारे मज्यमाने तमस्य हस्तावलम्बनं विष्णुं प्रणमामि परात्परं सर्वेश्वरस्य विभो परात्मन्ध्योऽखजः ऋषिकेश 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 नमोऽस्तु ते नृसिंहानन्त गोविन्द भूतभावन केशव दुरुक्तं दुष्कृतं ध्यायतं समयाघं नमोऽस्तु ते यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यं महदत् उग्रं तच्छम्यं नय केशव ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्ध्यातः पापं प्रशम्याच्युत यथापराहने सायाहने मध्याहने च तथा निशि कायेन मनसा वाचा कृतं पापमजानता जानता च ऋषिकेश पुण्डरीकाक्ष माधव नामत्रयोच्चारणतः पापं यातु मम क्षयं शरीरं मे ऋषिकेश पुण्डरीकाक्ष माधव पापं प्रशम्याद्य त्वं वाक् कृतं मम माधव यद्भुजन् यत् स्वप्नस्तिष्ठन् गच्छन् जाग्रत् यथा स्थितः कृतवान् पापमद्याहं कायेन मनसा गिरा यत् स्वल्पमपि यत् स्थूलं कुयोनि नरकावहं तद् यातु प्रशमं सर्वं वासुदेवानुकीर्तनात् परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकृतिते विष्णो यत् पापं तत् प्रणश्यतु
यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितम् सूर्यस्तत्पदं विष्णोस्तत्सर्वं समयत्वघम् पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि शरीरैर्मानसैर्वाग्यैः कृतैः पापैः प्रमुच्यते सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम् तस्मात् पापैः कृतैः जाप्य स्तोत्रं सर्वाघमर्दनम् प्रायश्चित्तम् अघौघानां स्तोत्रं व्रतकृते वरम् प्रायश्चित्तः स्तोत्रजपैर्विरतैर्नाशयति पातकम् ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। पुष्कर उवाच परदार परद्रव्य जीवहिंसादिके यदा प्रवर्तते निर्णामचित्तं प्रायश्चित्तं स्तुतिस्तदा विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः नमामि विष्णुं चित्तस्थम् अहङ्कारगतिं हरिं चित्तस्थम् ईश व्यक्तम् अनन्तम् अपराजितम् विष्णुमीड्यमशेषेण अनादिनिधनं विभुं विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत् यच्चाहङ्कारगो विष्णुर्यद्विष्णुर्मयि संस्थितं करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च तत्पापनाशमायातु तस्मिन्नेव हि चिन्तिते ध्याययो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात् तम् उपेन्द्रमहं विष्णुर्प्राणतार्तिर्हरं हरिं जगत्यस्मिन्निराधारे मज्यमाने तमस्यद् हस्तावलम्बनं विष्णुं प्रणमामि परात्परम् सर्वेश्वरस्य विभो परात्मन्योऽखजः ऋषिकेश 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 नमोऽस्तु ते नृसिंहानन्त गोविन्द भूतभावन केशव दुरुक्तं दुष्कृतं ध्यायतं सम्याघं नमोऽस्तु ते यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यं महदत् उग्रं तच्छम्यं नय केशव ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्ध्यातः पापं प्रशम्याच्युत यथापराहने सायाहने मध्याहने च तथा निशि कायेन मनसा वाचा कृतं पापमजानता जानता च ऋषिकेश पुण्डरीकाक्ष माधव नामत्रयोच्चारणतः पापं यातु मम क्षयं शरीरं मे ऋषिकेश पुण्डरीकाक्ष माधव पापं प्रशम्याद्य त्वं वाक् कृतं मम माधव यद्भुजन् यत् स्वप्नस्तिष्ठन् गच्छन् जाग्रत् यथा स्थितः कृतवान् पापमद्याहं कायेन मनसा गिरा यत् स्वल्पमपि यत् स्थूलं कुयोनि नरकावहं तद्यातु प्रशमं सर्वं वासुदेवानुकीर्तनात्
परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकृतिते विष्णो यत् पापं तत् प्रणश्यतु यत् प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितम् सूर्यस्तत्पदं विष्णोस्तत्सर्वं समयत्वघम् पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि शरीरैर्मानसैर्वाग्यैः कृतैः पापैः प्रमुच्यते सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम् तस्मात् पापैः कृतैः जाप्य स्तोत्रं सर्वाघमर्दनम् प्रायश्चित्तम् अघौघानां स्तोत्रं व्रतकृते वरम् प्रायश्चित्तः स्तोत्रजपैर्विरतैर्नाशयति पातकम् ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये पुष्कर उवाच परदार परद्रव्य जीवहिंसादिके यदा प्रवर्तते निर्णामचित्तं प्रायश्चित्तं स्तुतिस्तदा विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः नमामि विष्णुं चित्तस्थम् अहङ्कारगतिं हरिं चित्तस्थम् ईश व्यक्तम् अनन्तम् अपराजितम् विष्णुमीड्यमशेषेण अनादिनिधनं विभुं विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत् यच्चाहन्कारगो विष्णुर्यद्विष्णुर्मयि संस्थितं करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च तत्पापनाशमायातु तस्मिन्नेव हि चिन्तिते ध्याययो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात् तम् उपेन्द्रमहं विष्णुर्प्राणतार्तिर्हरं हरिं जगत्यस्मिन्निराधारे मज्यमाने तमस्य हस्तावलम्बनं विष्णुं प्रणमामि परात्परं सर्वेश्वरस्य विभो परात्मन्ध्योऽखजः ऋषिकेश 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 नमोऽस्तु ते नृसिंहानन्त गोविन्द भूतभावन केशव दुरुक्तं दुष्कृतं ध्यायतं समयाघं नमोऽस्तु ते यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यं महदत् उग्रं तत्क्षम्यं नय केशव ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्ध्यातः पापं प्रशम्याच्युत यथापराहने सायाहने मध्याहने च तथा निशि कायेन मनसा वाचा कृतं पापमजानता जानता च ऋषिकेश पुण्डरीकाक्ष माधव नामत्रयोच्चारणतः पापं यातु मम क्षयं शरीरं मे ऋषिकेश पुण्डरीकाक्ष माधव पापं प्रशम्याद्य त्वं वाक् कृतं मम माधव यद्भुजन् यत् स्वप्नस्तिष्ठन् गच्छन् जाग्रत् यथा स्थितः कृतवान् पापमद्याहं कायेन मनसा गिरा
यत् स्वल्पमपि यत् स्थूलं कुयोनि नरकावहं तद् यातु प्रशमं सर्वं वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकृतिते विष्णो यत् पापं तत् प्रणश्यतु। यत् प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितम्। सूर्यस्तत्पदं विष्णोस्तत्सर्वं समयत्वघम्। पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि शरीरैर्मानसैर्वाग्जैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम्। तस्मात् पापैः कृतैः जाप्य स्तोत्रं सर्वाघमर्दनम्। प्रायश्चित्तम् अघौघानां स्तोत्रं व्रतकृते वरम्। प्रायश्चित्तः स्तोत्रजपैर्विरतैर्नाशयति पातकम्। ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। पुष्कर उवाच परदार परद्रव्य जीवहिंसादिके यदा प्रवर्तते निर्णाम चित्तं प्रायश्चित्तं स्तुतिस्तदा। विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थम् अहङ्कारगतिं हरिं। चित्तस्थम् ईश व्यक्तम् अनन्तम् अपराजितम्। विष्णुमीड्यमशेषेण अनादिनिधनं विभुम्। विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत्। यच्चाहङ्कारगो विष्णुर्यद्विष्णुर्मयि संस्थितं। करोति कर्म भूतोऽसौ स्थावरस्य चरस्य च। तत्पापनाशमायातु तस्मिन्नेव हि चिन्तिते। ध्याययो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात्। तम् उपेन्द्रमहं विष्णुर्प्राणतार्तिर्हरं हरिं। जगत्यस्मिन्निराधारे मज्यमाने तमस्य हस्तावलम्बनं विष्णुं प्रणमामि परात्परम्। सर्वेश्वरस्य विभो परात्मन्योऽखजः। ऋषिकेश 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 नमोऽस्तु ते। नृसिंहानन्त गोविन्द भूतभावन केशव। दुरुक्तं दुष्कृतं ध्यायतं समयाघं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना। अकार्यं महदत् उग्रं तत्क्षम्यं नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण। जगन्नाथ जगद्ध्यातः पापं प्रशम्याच्युत। यथापराहने सायाहने मध्याहने च तथा निशि। कायेन मनसा वाचा कृतं पापमजानता। जानता च ऋषिकेश पुण्डरीकाक्ष माधव। नामत्रयोच्चारणतः पापं यातु मम क्षयम्। शरीरं मे ऋषिकेश पुण्डरीकाक्ष माधव। पापं प्रशम्याद्य त्वं वाक् कृतं मम माधव।
यद्भुजन् यत् स्वप्नस्तिष्ठन् गच्छन् जाग्रत् यथा स्थितः कृतवान् पापमद्याहं कायेन मनसा गिरा यत् स्वल्पमपि यत् स्थूलं कुयोनि नरकावहं तद् यातु प्रशमं सर्वं वासुदेवानुकीर्तनात् परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकृतिते विष्णो यत् पापं तत् प्रणश्यतु यत् प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं सूर्यस्तत्पदं विष्णोस्तत्सर्वं समयत्वघम् पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि शरीरैर्मानसैर्वाग्यैः कृतैः पापैः प्रमुच्यते सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम् तस्मात् पापैः कृतैः जाप्य स्तोत्रं सर्वाघमर्दनम् प्रायश्चित्तम् अघौघानां स्तोत्रं व्रतकृते वरम् प्रायश्चित्तः स्तोत्रजपैर्विरतैर्नाशयति पातकम् ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये पुष्कर उवाच परदार परद्रव्य जीवहिंसादिके यदा प्रवर्तते निर्णामचित्तं प्रायश्चित्तं स्तुतिस्तदा विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः नमामि विष्णुं चित्तस्थम् अहङ्कारगतिं हरिं चित्तस्थम् ईश व्यक्तम् अनन्तम् अपराजितम् विष्णुमेड्यमशेषेण अनादिनिधनं विभुं विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत् यच्चाहन्कारगो विष्णुर्यद्विष्णुर्मयि संस्थितं करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च तत्पापनाशमायातु तस्मिन्नेव हि चिन्तिते ध्याययो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात् तम् उपेन्द्रमहं विष्णुर्प्राणतार्तिर्हरं हरिं जगत्यस्मिन्निराधारे मज्यमाने तमस्य हस्तावलम्बनं विष्णुं प्रणमामि परात्परं सर्वेश्वरस्य विभो परात्मन्योऽखजः ऋषिकेश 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 नमोऽस्तु ते नृसिंहानन्त गोविन्द भूतभावन केशव दुरुक्तं दुष्कृतं ध्यायतं समयाघं नमोऽस्तु ते यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यं महदत् उग्रं तत्क्षम्यं नय केशव ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्ध्यातः पापं प्रशम्याच्युत यथापराहने सायाहने मध्याहने च तथा निशि कायेन मनसा वाचा कृतं पापमजानता जानता च ऋषिकेश पुण्डरीकाक्ष माधव नामत्रयोच्चारणतः पापं यातु मम क्षयं
शरीरं मे हृषीकेश पुण्डरीकाक्ष माधव पापं प्रसंयाद्य त्वं वाक् कृतं मम माधव यद्भुजन् यत् स्वप्नस्तिष्ठन् गच्छन् जाग्रत् यथा स्थितः कृतवान् पापमद्याहं कायेन मनसा गिरा यत् स्वल्पमपि यत् स्थूलं कुयोनि नरकावहं तद् यातु प्रशमं सर्वं वासुदेवानुकीर्तनात् परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकृतिते विष्णो यत् पापं तत् प्रणश्यतु यत् प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितम् सूर्यस्तत्पदं विष्णोस्तत्सर्वं समयत्वघम् पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि शरीरैर्मानसैर्वाग्यैः कृतैः पापैः प्रमुच्यते सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम् तस्मात् पापैः कृतैः जाप्य स्तोत्रं सर्वाघमर्दनम् प्रायश्चित्तम् अघौघानां स्तोत्रं व्रतकृते वरम् प्रायश्चित्तः स्तोत्रजपैर्विरतैर्नाशयति पातकम् ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये पुष्कर उवाच परदार परद्रव्य जीवहिंसादिके यदा प्रवर्तते निर्णामचित्तं प्रायश्चित्तं स्तुतिस्तदा विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः नमामि विष्णुं चित्तस्थम् अहङ्कारगतिं हरिं चित्तस्थम् ईश व्यक्तम् अनन्तम् अपराजितम् विष्णुमीड्यमशेषेण अनादिनिधनं विभुं विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत् यच्चाहन्कारगो विष्णुर्यद्विष्णुर्मयि संस्थितं करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च तत्पापनाशमायातु तस्मिन्नेव हि चिन्तिते ध्याययो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात् तम् उपेन्द्रमहं विष्णुर्प्राणतार्तिर्हरं हरिं जगत्यस्मिन्निराधारे मज्यमाने तमस्य हस्तावलम्बनं विष्णुं प्रणमामि परात्परं सर्वेश्वरस्य विभो परात्मन्ध्योखजः ऋषिकेश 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 नमोऽस्तु ते नृसिंहानन्त गोविन्द भूतभावन केशव दुरुक्तं दुष्कृतं ध्यायतं समयाघं नमोऽस्तु ते यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यं महदत् उग्रं तत्क्षम्यं नय केशव ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्ध्यातः पापं प्रशम्याच्युत यथापराहने सायाहने मध्याहने च तथा निशि कायेन मनसा वाचा कृतं पापमजानता
जानता च हृषीकेश पुण्डरीकाक्ष माधव। नाम त्रयोच्चारणतः पापं यातु मम क्षयम्। शरीरं मे हृषीकेश पुण्डरीकाक्ष माधव। पापं प्रसंयाद्य त्वं वाक् कृतं मम माधव। यद्भुजन् यत् स्वप्नस्तिष्ठन् गच्छन् जाग्रत् यथा स्थितः। कृतवान् पापमद्याहं कायेन मनसा गिरा। यत् स्वल्पमपि यत् स्थूलं कुयोनि नरकावहं। तद् यातु प्रशमं सर्वं वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत्। तस्मिन् प्रकृतिते विष्णो यत् पापं तत् प्रणश्यतु। यत् प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितम्। सूर्यस्तत्पदं विष्णोस्तत्सर्वं समयत्वघम्। पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि। शरीरैर्मानसैर्वाग्जैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम्। तस्मात् पापैः कृतैः जाप्य स्तोत्रं सर्वाघमर्दनम्। प्रायश्चित्तम् अघौघानां स्तोत्रं व्रतकृते वरम्। प्रायश्चित्तः स्तोत्रजपैर्विरतैर्नाशयति पातकम्। ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये। पुष्कर उवाच परदार परद्रव्य जीवहिंसादिके यदा। प्रवर्तते निर्णामचित्तं प्रायश्चित्तं स्तुतिस्तदा। विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थम् अहङ्कारगतिं हरिं। चित्तस्थम् ईश व्यक्तम् अनन्तम् अपराजितम्। विष्णुमीड्यमशेषेण अनादिनिधनं विभुम्। विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यत्। यच्चाहङ्कारगो विष्णुर्यद्विष्णुर्मयि संस्थितं। करोति कर्म भूतोऽसौ स्थावरस्य चरस्य च। तत्पापनाशमायातु तस्मिन्नेव हि चिन्तिते। ध्याययो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात्। तम् उपेन्द्रमहं विष्णुर्प्राणतार्तिर्हरं हरिं। जगत्यस्मिन्निराधारे मज्यमाने तमस्य। हस्तावलम्बनं विष्णुं प्रणमामि परात्परम्। सर्वेश्वरस्य विभो परात्मन्ध्योऽखजः। ऋषिकेश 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 नमोऽस्तु ते। नृसिंहानन्त गोविन्द भूतभावन केशव। दुरुक्तं दुष्कृतं ध्यायतं समयाघं नमोऽस्तु ते। यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना। अकार्यं महदत् उग्रं तत्क्षम्यं नय केशव। ब्रह्मण्यदेव गोविन्द परमार्थपरायण। जगन्नाथ जगद्ध्यातः पापं प्रशम्याच्युत।
यथापराहने सायाहने मध्याहने च तथा निशि कायेन मनसा वाचा कृतं पापमजानता जानता च हृषीकेश पुण्डरीकाक्ष माधव नामत्रयोच्चारणतः पापं यातु मम क्षयं शरीरं मे हृषीकेश पुण्डरीकाक्ष माधव पापं प्रसंयाद्य त्वं वाक्कृतं मम माधव यद्भुजन् यत् स्वप्नस्तिष्ठन् गच्छन् जाग्रत् यथा स्थितः कृतवान् पापमद्याहं कायेन मनसा गिरा यत् स्वल्पमपि यत् स्थूलं कुयोनि नरकावहं तद् यातु प्रशमं सर्वं वासुदेवानुकीर्तनात् परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकृतिते विष्णो यत् पापं तत् प्रणश्यतु यत् प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं सूर्यस्तत्पदं विष्णोस्तत्सर्वं समयत्वघम् पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि शरीरैर्मानसैर्वाग्जैः कृतैः पापैः प्रमुच्यते सर्वपापगृहादिभ्यो याति विष्णोः परं पदं तस्मात् पापैः कृतैः जाप्य स्तोत्रं सर्वाघमर्दनं प्रायश्चित्तम् अघौघानां स्तोत्रं व्रतकृते वरं प्रायश्चित्तः स्तोत्रजपैर्विरतैर्नाशयति पातकम् ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये पुष्कर उवाच परदार परद्रव्य जीवहिंसादिके यदा प्रवर्तते निर्णामचित्तं प्रायश्चित्तं स्तुतिस्तदा विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः नमामि विष्णुं चित्तस्थम् अहङ्कारगतिं हरिं चित्तस्थम् ईश व्यक्तम् अनन्तम् अपराजितम् विष्णुमीड्यमशेषेण अनादिनिधनं विभुं विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यच्चाहन्कारगो विष्णुर्यद्विष्णुर्मयि संस्थितं करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च तत्पापनाशमायातु तस्मिन्नेव हि चिन्तिते ध्याययो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात् तम् उपेन्द्रमहं विष्णुर्प्राणतार्तिर्हरं हरिं जगत्यस्मिन्निराधारे मज्यमाने तमस्य हस्तावलम्बनं विष्णुं प्रणमामि परात्परं सर्वेश्वरस्य विभो परात्मन्ध्योखजः ऋषिकेश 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 नमोऽस्तु ते नृसिंहानन्त गोविन्द भूतभावन केशव दुरुक्तं दुष्कृतं ध्यायतं समयाघं नमोऽस्तु ते यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यं महदत् उग्रं तच्छम्यं नय केशव
ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्ध्यातः पापं प्रशम्याच्युत यथापराहने सायाहने मध्याहने च तथा निशि कायेन मनसा वाचा कृतं पापमजानता जानता च हृषीकेश पुण्डरीकाक्ष माधव नामत्रयोच्चारणतः पापं यातु मम क्षयं शरीरं मे हृषीकेश पुण्डरीकाक्ष माधव पापं प्रशम्याद्य त्वं वाक् कृतं मम माधव यद्भुजन् यत् स्वप्नस्तिष्ठन् गच्छन् जाग्रत् यथा स्थितः कृतवान् पापमद्याहं कायेन मनसा गिरा यत् स्वल्पमपि यत् स्थूलं कुयोनि नरकावहं तद् यातु प्रशमं सर्वं वासुदेवानुकीर्तनात् परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकृतिते विष्णो यत् पापं तत् प्रणश्यतु यत् प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितम् सूर्यस्तत्पदं विष्णोस्तत्सर्वं समयत्वघम् पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि शरीरैर्मानसैर्वाग्जैः कृतैः पापैः प्रमुच्यते सर्वपापग्रहादिभ्यो याति विष्णोः परं पदम् तस्मात् पापैः कृतैः जाप्य स्तोत्रं सर्वाघमर्दनम् प्रायश्चित्तम् अघौघानां स्तोत्रं व्रतकृते वरम् प्रायश्चित्तः स्तोत्रजपैर्विरतैर्नाशयति पातकम् ततः कार्याणि संसिद्ध्यै तानि वै भुक्तिमुक्तये।